ॐ श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्दिवन्तोऽष्टूयमानोऽप्यगुणो विभ्रविजयते तरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायप्रतिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तिङन्तभागं पठन्तः स्मः। तत्र गतपाठे तिङन्ते यङ्लुक् प्रकरणस्य सम्पन्नता अभूत्। अस्य प्रकरणस्य अन्तिमः 13 पाठः अस्माकं क्रमे सम्पन्नः। तत्र तावत् तुर्वी इति हिंसार्थकः यः धातुः विगतपाठे अस्माभिः आरब्धः आसीत्। राल्लोपः न धातु आर्धधातु न धातुलोप आर्धधातु इति अपि सूत्रं पठितम् आसीत्। तस्य तुर्वी इति धातोः लटि प्रथमपुरुषस्य द्विवचनादारभ्य रूपाणि अस्माभिः सर्वाणि अपि तोतूर्तः तोतूर्वति इत्यादीनि साधितानि। तथैव थुर्वी इत्यस्य तोथोर्ति, दुर्वी इत्येतस्य दोदोर्ति, धुर्वी इत्येतस्य दोधोर्ति इत्यादीनि रूपाणि सर्वेषु अपि लकारेषु अस्माभिः साधितानि। ततः मूर्च्छा इति धातुम् आदाय, मूर्च्छा मोहसमुच्छ्राययोः इति अर्थे धातुम् आदाय अस्माभिः तत्र रूपाणि उक्तानि। तत्र मोमूर्ति, मोमूर्तः, मोमूर्च्छति इत्यादीनि मूले उक्तानि रूपाणि पुरस्कृत्य अस्माभिः सर्वाणि अपि रूपाणि उक्तानि। अन्ते तत्र अज इति धातुः यस्य स्थाने वि इति आदेशो भवति, तद्धातुसन्दर्भे कश्चन विशेषः उक्तः। अयं गत्यर्थकोऽपि भवति धातुः, क्षेपणार्थकोऽपि भवति। अतः तत्र उक्तम् आर्धधातुके इति विषयसप्तमी। तेन यङि विवक्षिते अजेर्वी वेवीयते इति रूपं सिद्ध्यति। अस्य यङ् लुक् नास्ति। लुकापहारे विषयत्वासम्भवेन वी भावस्य प्रवृत्तेः, नाम अस्यापि यङ् लुक् प्रयोगाः न भवन्ति, यङन्तास्तु प्रयोगाः भवन्ति इति कश्चन विशेषः भाष्यादिग्रन्थस्थः अत्र प्रतिपादितः। भाष्यादौ अस्ति वा इति द्रष्टव्यं, परन्तु विशेषस्तु अस्ति अत्र इति पठित्वा गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थमासन्। वेवीयते इति ननु अजेर्वी भावानन्तरं यङि सति तस्य यङोचि च इति पाक्षिको लुक् कुतो नोदाह्रियते इत्यत आह। अस्य यङ् लुक् नास्ति इति विषयत्वेति लुका लुप्तयङो भाविज्ञानविषयत्वाभावेन इत्यर्थः इति तत्र अस्माभिः यङ् लुक् प्रकरणं तस्य व्याख्याभागश्च एतावान् पठितः। यङ् लुक् प्रकरणं च समाप्तिं प्रति नीतम्। अयम् अस्माकं क्रमे अन्तिमः पाठः। अस्य प्रकरणस्य 13 पाठः प्रवृत्तोऽभूत्। मित्राणि, अधुना अग्रिमस्य प्रकरणस्य अस्माकं क्रमे आरम्भो भवति। नाम तिङन्ते अग्रिमं प्रकरणं भवति नामधातुप्रकरणम्। अस्य नामधातुप्रकरणस्य अस्माकं क्रमे तत्र प्रथमः पाठः, अग्रिमः पाठः अधुना आरब्धो भवति। तत्र मूले कथयति ग्रन्थकारः अथ तिङन्ते नामधातुप्रकरणम् इति। नामधातवः अत्र अस्माभिः साधयिष्यन्ते। नामधातुत्वम् अस्माकं कृते नूतनः विषयः नास्ति। इतः प्राक्तनप्रकरणेषु तत्र अस्माभिः केषुचित् विशिष्टेषु विचारेषु नामधातुप्रकरणसम्बद्धाः विचाराः तत्र श्रुता एव। तत्र शब्दाधिकारे कमल इव आचरति इत्यत्र तत्र कमलम् इव आचरति तत्र इत्येतस्मिन् अर्थे नामधातुत्वात् क्विपि अथवा विचिसति कमल् इति लकारान्तशब्दः यः पठितः तस्य सिद्धिः वा तस्य सिद्धिविषयो वा भूत् अथवा इतरत्र वा भवेत्। अतः प्रकृतप्रकरणे एतावता अस्माभिः ये धातवः पठिताः तत्र
वस्तुतः भ्वादिप्रकरणादारभ्य चुरादिप्रकरणं यावत् उपद्विसहस्रं धातवः ये पठिताः तेषु धातुषु अत्र प्रयोगः न भवति। अत्र कस्यचित् सुबन्तस्य रूपस्य सुबन्तस्य शब्दस्य प्रातिपदिकभूतस्य शब्दस्य अत्र वयं प्रयोगं कुर्मः। तस्य नाम नामपदम् अत्र किञ्चन भवति। नामपदं नाम सुबन्तं किमपि तस्य नामपदस्य अथवा शब्दरूपस्य धातुत्वेन अत्र अस्माभिः प्रयोगः क्रियते। तस्य धातुत्वं सम्पाद्य ततः अनन्तरं तत्र रूपाणि नाम क्रियापदानि अस्माभिः तिङन्तानि क्रियापदानि अत्र उच्यन्ते इति विशेषः अत्र प्रकरणे भवति। अत एव अस्य प्रकरणस्य नामधातुप्रकरणम् इति उच्यते। नाम नामानि अत्र धातवः जायन्ते तेभ्यश्च सा व्यवस्था नाम तिङादिप्रत्ययोत्पत्तिव्यवस्था तथैव भवति यथा शुद्धेभ्यो धातुभ्यः भवति। यद्यपि नामस्वपि मूलतः धातुरेव कश्चन भवति तथापि प्रकृते तिङाद्युत्पत्त्यर्थं नाम तिङां प्रत्ययानाम् उत्पत्त्यर्थं मूलधातुः स्वीक्रियते। अत्र नामपदं किञ्चन भवति तस्य नाम्नः अत्र धातुत्वं सम्पाद्यते ततः तिङाद्युत्पत्तिः भवति क्रियापदानि साध्यन्ते। कथं तानि क्रियापदानि भवन्ति तेषां स्वरूपम् अस्माभिः क्रमशः अग्रे ज्ञास्यत एव। अपि च अत्र ये केचन क्यच क्यश क्विप् इत्यादयः प्रत्ययाः विहिताः वर्तन्ते तेषाम् अपि अत्र धातुसंज्ञा अस्माभिः सनाद्यन्ता धातवः इत्यनेन वक्ष्यते। धातुत्वात् तत्रापि सुबादिप्रत्यय उत्पत्तिः अस्माभिः करिष्यते। तत्सर्वम् अनुपदमेव सर्वं स्फुटीभविष्यति। तत्र कथयति व्याख्याता अथ नामधातुप्रक्रिया निरूप्यन्ते इति। नामधातुप्रक्रियाः वर्तन्ते ताः प्रक्रियाः अधुना निरूप्यन्ते इति कथयति। तत्र सूत्रम् आदौ पठनीयं वर्तते। यतः कश्चन नाम कस्यचन नाम्नः अस्माभिः धातुत्वेन विपरिणामः कर्तव्यः यदि तर्हि कश्चन प्रत्ययः कस्मिंश्चित् विशिष्टे अर्थे अपेक्षित एव भवति। कञ्चन प्रत्ययविषये नाम सनादिप्रत्ययः इति भावः। नाम कञ्चन प्रत्ययं विना वयम् एतेषां नाम्नाम् अथवा कस्यचित् नाम्नः धातुत्वं कर्तुम् अथवा धातुत्वेन विपरिणामं कर्तुं नैव शक्नुमः। अतः तादृशप्रत्ययकोटौ क्यच् इति कश्चन प्रत्ययः भवति। तत्प्रत्ययविधायकं सूत्रं प्रथमम् अत्र उच्यमानं वर्तते। तद्धि एवं सुप आत्मनः क्यच् इति। यथा वयं मङ्गलं प्रतिदिनं कुर्मः एव प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः नाम उत्तरार्धे प्रमुखतया तृतीयाध्यायगोचराः प्रत्यया उच्यन्ते। इतराध्यायसम्बद्धानि यानि सूत्राणि तानि तु तृतीयाध्यायसूत्रविहितप्रत्ययप्रक्रियाक्रमानुरोधेन प्रकृते उत्तरार्धे स्वीक्रियन्ते। अर्थात् तृतीयाध्यायस्य ये प्रत्ययाः वर्तन्ते तैः यानि पदानि सिद्धानि भवन्ति तेषां पदानां सिद्ध्यर्थम् अन्यानि यानि सूत्राणि भवन्ति तानि सूत्राणि अत्र यथापेक्षं प्रक्रियाक्रमानुरोधेन स्वीक्रियन्ते। वस्तुतस्तु उत्तरार्धे तृतीयाध्यायगोचराणां प्रत्ययानामेव प्राधान्येन प्रतिपादनं च वर्तते। एवं खलु? अत एव तत्र वयं यदा एतद् तिङन्तभागं समाप्य कृत्भागं यदा गृहीष्यामः तत्रापि तृतीयाध्यायः एव अस्ति। एवं खलु? अस्तु, अतः
इदमपि तार्कीकं सूत्रमेव भवति तत्रापि अष्टमं सूत्रं भवति इतः प्राक्तनेषु सूत्रेषु कानिचन सूत्राणि अस्माभिः पठितानि कानिचन तत्र अधुना अग्रे पठनीयानि वर्तन्ते इतः पूर्वं प्रत्ययः परश्च गुप्तिजिगद्भ्यः सन् मानवदांशान् विहोदीर्घश्चाभ्यासस्य एवं खलु तत्र धातोः कर्मणः स्वानकर्तृकादिच्छायां वा इत्यपि पठितं खलु आद्युदात्तः इति सूत्रम् अपि च अनुदात्तौ सुप्पितौ इति च सूत्रम् अग्रे पठिष्यते तत्सूत्रद्वयम् इतोपि एतावता न पठितं वर्तते इति भवतु नाम सुवात्मनः क्यज इति प्रथमे सूत्रे यानि पदानि सन्ति तेषां पदानां वयम् अधुना पदपरिचयं प्राप्नुयाम तत्र सुपः इति पञ्चम्यन्तं भवति पञ्चमी विभक्तेः एकवचनान्तं भवति आत्मनः इति षष्ठ्यन्तं षष्ठीविभक्तेः एकवचनान्तं भवति क्यच् इति च प्रथमान्तं भवति प्रथमाविभक्तेः एकवचनान्तम् इदं च भवति आहत्य त्रीणि पदानि अस्मिन् सूत्रे भवन्ति ततः प्रकृते किं किम् अनुवर्तते इति व्याख्यात्र वक्ष्यते प्रत्ययः परश्च इति तु अनुवर्तते एव व्याख्याता कथयति प्रत्ययग्रहणपरिभाषया सुबन्तादिति लभ्यते सुपः सुप् नाम कस्य नाम वर्तते प्रत्ययसङ्घातविशेषस्य संज्ञा कस्यचित् नाम वर्तते खलु एवं खलु सुप् इति पाणिनिना असकृतसूत्रेषु विहितः सुबोधातु प्रातिपदिको इति वा सुमन्तं सुप्तिङन्तं पदम् इति वा प्रकृते वा भवतु तच्च तत्र सु इत्येतस्य आरभ्य सुप् इति सप्तमी बहुवचनस्य पकारेण प्रत्याहाररूपेण तत्र अस्माभिः गृह्यते इत्यपि वयं जानीमः एवं खलु अग्रे कथयति धातोः कर्मणः अर्थात् धातोः कर्मणः समानकर्तृकादिच्छायां वा इति सूत्रात् कर्मण इच्छायां वा इत्यनुवर्तते कर्मणः इच्छायां वा इत्यनयोः अनुवर्तनं भवति तत्र कथयति कर्मणः इति पञ्चमी कोऽर्थः लभ्यते कथयति कर्मकारकादिति लभ्यते कर्म च वयं जानीमः विस्तरेण अस्माभिः कारकप्रकरणे पठितं वर्तते कीदृशं कर्म अत्र वर्तते इति उदाहरणैः भवताम् इतोपि स्पष्टता भविष्यति कथयति सन्निधानात् इच्छां प्रति एव कर्मत्वं विवक्षितं नाम प्रकृते कर्मणः इति अनुवर्तते पुनः इच्छायां वा इत्यपि अनुवर्तते अतः प्रकृते इच्छा या वर्तते ताम् इच्छां प्रति एव कर्मत्वं नाम क्रिया अत्र इच्छाक्रियायाः अत्र सन्निधानत्वं वर्तते खलु नाम गतसूत्रस्य पदानाम् अनुवृत्तिकारणात् प्रकृते इच्छारूपिणी क्रिया एव लभ्यमाना वर्तते खलु अतः प्रकृते तां प्रति एव नाम ताम् इच्छां प्रति एव अत्र कर्मत्वम् अपेक्षितं वर्तते सम्यक् यस्मात् प्रत्ययविधानमग्रे कर्तव्यं वर्तते तत् मन्दं मन्दं पूर्णतया स्पष्टता भविष्यति इति अग्रे कथयति आत्मन् शब्दः स्वपर्यायः स्व आत्मा इत्येतस्मिन् अर्थे स्व इति शब्दः प्रयुज्यते खलु अतः स्व अथवा तत्र एवं स्व नाम आत्मा अस्य स्वकीयः इति किञ्चित् भिन्नः गच्छति विषयः स्व नाम स्वयमेव आत्मा इति अर्थः अत्र अवगन्तव्यः आत्मन् इति शब्देन यस्य षष्ठी मूले दृश्यते आत्मनः इति कथयति तादर्थ्यस्य शेषत्वविवक्षायां षष्ठी इति वस्तुतः तादर्थ्यम् अस्ति अत्र नाम आत्मनः कृते इति अर्थः यद्यपि अत्र विवक्षितः वर्तते परन्तु तादृशतादर्थ्यस्य अत्र शेषत्वेन विवक्षायां षष्ठी प्रयुज्यते
शेषषष्ठी एषा वर्तते। वस्तुतः तादर्थ्यः अत्र वर्तते, नाम आत्मनः कृते, आत्मार्थम् इति वा अर्थः अत्र अवगन्तव्यः। सम्यक् अग्रे स्वार्थात् कर्मण इति लभ्यते। स्वार्थं यत् कर्म वर्तते, नाम स्वनिमित्तं स्वस्य कृते यत् कर्म वर्तते तादृशकर्मवाचकात् प्रत्ययः भवति इत्युच्यते। कथयति स्वश्च इच्छायां सन्निधापितत्वात् एषिता एव विवक्षितः। नाम स्वः तर्हि कः इति चेत् कथयति स्वश्च इच्छायां, तत्र उक्तं खलु आत्मशब्दः स्वपर्यायः, सन्निधापितत्वात्, नाम इच्छायां सन्निधापितत्वात् एषिता एव विवक्षिता। नाम एषिता यः इच्छां करोति, तृजन्तः एषिता इति, सः एव अत्र स्व इत्यनेन विवक्षितः वर्तते। तद् उदाहरणे इतोपि स्फुटीभविष्यति। कथयति तथा च स्वस्मै यदिष्यते कर्मकारकं तद्वृत्तेः सुबन्तात्, कर्मकारं नाम तद्वृत्तेः नाम कर्मार्थः, कर्मार्थे प्रयुज्यमानः यः अस्ति शब्दविशेषः, तादृशसुबन्तात् इच्छायां क्यज् वा स्यात् इति फलति। भविष्यति सुबन्तादेव, यतः सूत्रे साक्षात् उक्तं खलु सुपः इति। क्यज् वा नाम विकल्पेन क्यच् प्रत्ययः भवति। कथयति तदिदम् अभिप्रेत्याः इषिकर्मण एषितृसम्बन्धिन इत्यादिना। मूले पश्यन्तु, इषिकर्मणः एवं खलु, नाम ईश इच्छाक्रिया या वर्तते अथवा ईशधातुः यः वर्तते तस्य कर्मरूपं यद् वर्तते, इषिकर्मणः एषितृसम्बन्धिनः यः एषिता वर्तते, नाम इच्छुकः यः वर्तते, इच्छां करोति, कस्य तादृश इषिकर्मीभूतस्य, इषिसम्बन्धिनः, सः इषि, तद् इषिकर्म इषिसम्बन्धी अपि वर्तते। अतः तादृश इषिसम्बन्धिनः सुबन्तात्, तस्य सुबन्तत्वमेव अपेक्षितं, सुबन्तात् इच्छायामर्थे क्यच् प्रत्ययो वा स्यात्। आत्मनः पुत्रमिच्छति पुत्री यदि इति अग्रे भविष्यति, रूपाणि वयं साधयिष्यामः। क्यच् प्रत्ययो भवति। एवं खलु व्याख्याता कथयति एषित्रर्थादिषि कर्मण इत्यर्थः। एषितृ अर्थात् इषिकर्मणः, नाम एषितुः निमित्तं यद् इषिकर्म वर्तते तस्मात् अत्र सुबन्तात् इच्छायामर्थे क्यच् प्रत्ययो भवति इति शब्दान्तरैः उक्तः सूत्रार्थः। तावदेव। अग्रे कथयति, अग्रे पुनः शब्दान्तरैः कथयन् अस्ति एषित्रा स्वार्थं यदिष्यते, नाम एषिता यः वर्तते सः स्वस्य कृते यदिच्छति तत् कर्मकारकरूपं भवेत्। कर्मकारकं तद्वाचकात् सुबन्तात् इति यावत्, तद्वाचकात् सुबन्तात् तत्र प्रत्ययो भवति इत्युच्यते। एवं खलु इति कश्चन विशिष्टः अर्थः पठितः। तदनन्तरम् इदम् उदाहरणमपि द्रष्टव्यं वर्तते। अग्रे कथयति धात्ववयवत्वात् सुबुलुकु इति। नाम क्यच अत्र यः वर्तते सः धात्ववयव, नाम क्यजन्तः अत्र यावान् भागः लभ्यते तस्य धातुत्वं भवति। कथं तद् कथयति सुबन्तात् क्यचीकृते तदन्तस्य सनाद्यन्ताधातवः इति धातुत्वादिति भावः। एवं खलु सनाद्यन्ता नाम एतेषाम् अत्र सर्वत्र नामधातुप्रकरणे ये प्रत्ययाः विधाः सन्ति तेषां सनाद्यन्ताधातवः इत्यनेन धातुसंज्ञा बोध्या। किमुक्तं धात्ववयवत्वात् सुबुलुकु, किं तद् सुबो धातु प्रातिपदिकयोः इत्यनेन सुबुलुक् भवति इति भावः। एवं खलु समीचीनं। तर्हि
यद्यपि मूले प्रयोगः पश्चात् वक्ष्यते, ततः पूर्वम् एकं कार्यम् इतोपि पठनीयं वर्तते, यस्य निष्पादयिष्यमाणप्रयोगे तत्र अस्माभिः निष्पादयिष्यमाण उदाहरणे यस्य सूत्रस्य प्रयोगः कर्तव्यः वर्तते, तत् सूत्रम् इतोपि एकं पठनीयं वर्तते। तत् सूत्रं भवति क्यचि च इति। तत्र क्यचि इति सप्तम्यन्तं पदं भवति, सप्तमी विभक्तेः एकवचनान्तं। च इति अव्ययपदं भवति। साप्तमिकमिदं सूत्रं, तत्र व्याख्याता कथ्यते अस्य चौ इत्यतः अस्य इत्यनुवर्तते। ईघ्राध्वोः इत्यतः ईग्रहणं चेति मत्वा शेषं पूरयति अस्येति। मूले सूत्रार्थः द्रष्टव्यः। व्याख्याता कथ्यते अकारस्य इत्यर्थः। मूले पश्यतु, अस्य अर्थात् अकारस्य ईत् स्यात् कदा? क्यचि, यदा क्यच् परतः भवति तदा इति भावः। सम्यक् उदाह्रियते। किं? पुत्रीयति। तर्हि विग्रहः कथं? मूले अस्ति खलु, आत्मनः पुत्रमिच्छति, नाम आत्मार्थं पुत्रम् इच्छति, पुत्रः मम भवतु इति। तर्हि यः इच्छति सः पुत्रीयति, सः पुत्रीयति नाम सः आत्मनः पुत्रम् इच्छति इति भावः। दशरथः पुत्रीयति नाम पुत्रान् वा आत्मनः इच्छति इति भावः। कथयति क्यचि पुत्र य, तर्हि आत्मनः पुत्रम् इच्छति इति तु लौकिकविग्रहः, नाम अत्रापि कश्चन क्रमः भवति, तथैव अग्रे सर्वत्र सः क्रमः आश्रयणीयः। अलौकिकविग्रहः आत्मन् क्षन्तव्यः, पुत्र क्यच्, क्यचः य अवशिष्य, पुत्र य, सनाद्यन्ता धातवः इत्यनेन धातुसंज्ञा स्वो धातु प्रातिपदिकयोः इत्यनेन अम् इत्यस्य लुक् पुत्र य इति अवशिष्यते। तत्र कथयन् अस्ति व्याख्याता। किं? पुत्र य इति स्थिते ईत्वे, नाम क्यचि ईत् स्यात् इति उक्तं खलु, क्यचि च इति पठितं खलु। अतः पुत्र य इति स्थिते ईत्वे, पुत्र इत्यत्र अन्त्यः यः अकारः वर्तते तस्य अकारस्य स्थाने ईत् भवति। पुत्री य इति धातोः, अस्य पुत्रीय इत्येतस्य धातुसंज्ञा कृता एव अस्ति खलु, सनाद्यन्ता धातवः इत्यनेन, धातोः लडादिरित्यर्थः। एवं खलु, लटि तिपि शपि पररूपे पुत्रीयति इति रूपं भवति इति भावः। एवं खलु। अतः तत्र तदेव लटः स्थाने तिप्, मध्ये शप् विकरणप्रत्ययोऽपि आयाति। अस्य कस्मिंश्चित् गणे अन्तर्भावः, नाम नामधातूनां गणेषु अन्तर्भावः कर्तव्यः चेत् शब्विकरणे एव अस्य अन्तर्भावः कर्तव्यः इत्येव वक्तव्यं। यतोहि शप् तु भवत्येव तस्य कथञ्चित्, नाम गणान्तरे अयं धातुः पठितः स्यात् इति तु नास्ति खलु, येन विकरणान्तरेण अस्य शपः बाधः स्यात्। आम्, तत्तल्लकारे शपः लुक् वा तद् किमपि भविष्यति एव। यथा लिटि नाम यत्र यत्र आर्धधातुकत्वं भविष्यति तत्र शपः प्रसङ्गः न भविष्यति इति भावः। समीचीनम्। अग्रे कथयति किं? पुत्रीयति इति साधितं खलु, आत्मनः किं? राज्ञः पुत्रमिच्छति। देवदत्तः राज्ञः पुत्रमिच्छति। अत्र आत्मनः पुत्रं न इच्छति, राजा तु अन्यः कश्चन, तस्य पुत्रमिच्छति। अतः प्रकृते केचन भवति। तदेव कथयति। किं कथयति अग्रे? पदविधित्वेन समर्थपरिभाषायाः प्रवृत्तेः महान्तं पुत्रमिच्छति इत्यत्र पुत्रशब्दान्न क्यच्, अयं भिन्नः विषयः। परन्तु आत्मनः किम् इत्येतस्य प्रत्युदाहरणं तु अत्रैव सम्पन्नं भवति। राज्ञः पुत्रमिच्छति। अत्र राजा कश्चन अन्यः, राजा न स्वः, न अहन्न राजा, राजा कश्चन अन्यः, तस्य पुत्रमिच्छति चेत् तर्हि तत्र वाक्यमेव प्रयोक्तव्यं, तत्र अयं केचन भवति। अतः आत्मनः इति दलनिवेशः कृतः वर्तते। तद्दलनिवेशाभावात् तु तत्र
राज्ञः पुत्रम् इच्छति इत्यत्रापि प्रत्ययः स्यात्, यस्तु अनिष्टः स्यात्, नापेक्षितः स तु। समीचीनम्। अग्रे केचन अन्ये विचाराः सन्ति। वयं पुत्रीय इति नामधातोः सर्वेषु लकारेषु रूपाणि आदौ कथयामः, तत एव अग्रे गच्छामः। अस्तु। पुत्रीयति, पुत्रीयतः, पुत्रीयन्ति, पुत्रीयसि, पुत्रीयथः, पुत्रीयथः, पुत्रीयामि, पुत्रीयावः, पुत्रीयामः। अत्र तु रूपाणि सरलानि एव, यङ्लुक्वत्। अत्र महान् बुद्धिव्यायामः नास्ति, परन्तु सिद्धान्तः तु ज्ञेयः। नामधातुसम्बद्धाः सिद्धान्ताः तत्र तत्र ते तु सूक्ष्मतया ग्राह्याः एव भवन्ति सर्वत्रापि। अस्तु। पुत्रीयधातोः लिटि कास्यनेकाजां वक्तव्यः लिटि इति भविष्यत्येव। अतः आम् भवति, आमन्तात् कृभस्तीनामपि अनुप्रयोगः भविष्यति। अतः लिटि पुत्र्याञ्चकार, पुत्र्याञ्चक्रतुः, पुत्र्याञ्चक्रुः, पुत्र्याञ्चकर्थ, पुत्र्याञ्चक्रतुः, पुत्र्याञ्चक्र, पुत्र्याञ्चकार, पुत्र्याञ्चक्र, पुत्र्याञ्चकृव, पुत्र्याञ्चकृम। भुवि लिटि पुत्रीयां बभूव, पुत्रीयां बभूवतुः, पुत्रीयां बभूवुः, पुत्रीयां बभूविथ, पुत्रीयां बभूवथुः, पुत्रीयां बभूव, पुत्रीयां बभूव, पुत्रीयां बभूविव, पुत्रीयां बभूविम। ततः असि लिटि पुत्रीयामास, पुत्रीयामासतुः, पुत्रीयामासुः, पुत्रीयामासिथ, पुत्रीयामासथुः, पुत्रीयामास, पुत्रीयामास, पुत्रीयामासिव, पुत्रीयामासिम। समीचीनं। ततः अग्रे लुट् भवति पुत्रीयिता, पुत्रीयितारौ, पुत्रीयितारः, पुत्रीयितासि, पुत्रीयितास्थः, पुत्रीयितास्थ, पुत्रीयितास्मि, पुत्रीयितास्वः, पुत्रीयितास्मः। लुटि पुत्रीयिष्यति, पुत्रीयिष्यतः, पुत्रीयिष्यन्ति, पुत्रीयिष्यसि, पुत्रीयिष्यथः, पुत्रीयिष्यथः, पुत्रीयिष्यामि, पुत्रीयिष्यावः, पुत्रीयिष्यामः। लोटि पुत्रीयतु, पुत्रीयतात्, पुत्रीयतां, पुत्रीयन्तु, पुत्रीय, पुत्रीयतात्, पुत्रीयतं, पुत्रीयत, पुत्रीयाणि, पुत्रीयाव, पुत्रीयाम। लङि अपुत्रीयत्, अपुत्रीयताम्, अपुत्रीयन्, अपुत्रीयः, अपुत्रीयतम्, अपुत्रीयत, अपुत्रीयम्, अपुत्रीयाव, अपुत्रीयाम। ततः विधिलिङि पुत्रीयेत्, पुत्रीयेतां, पुत्रीयेयुः, पुत्रीयेः, पुत्रीयेतं, पुत्रीयेत, पुत्रीयेयं, पुत्रीयेव, पुत्रीयेम। आशीर्लिङि पुत्रीयात्, पुत्रीयास्तां, पुत्रीयासुः, पुत्रीयाः। यकारद्वयस्य श्रवणं भविष्यति, यकारोत्तरवर्तिनः कारस्य लोपः भविष्यति। पुत्रीयाः, पुत्रीयास्तं, पुत्रीयास्त, पुत्रीयासं, पुत्रीयास्व, पुत्रीयास्म। लुङि अपुत्रीयीत्, अपुत्रीयिष्टाम्, अपुत्रीयिषुः, अपुत्रीयीः, अपुत्रीयिष्टम्, अपुत्रीयिष्ट, अपुत्रीयिषम्, अपुत्रीयिष्व, अपुत्रीयिष्म। लृङि अपुत्रीयिष्यत्, अपुत्रीयिष्यताम्, अपुत्रीयिष्यन्, अपुत्रीयिष्यः, अपुत्रीयिष्यतम्, अपुत्रीयिष्यत, अपुत्रीयिष्यम्, अपुत्रीयिष्याव, अपुत्रीयिष्याम। अपि च अत्र विषयः एकः स्मर्तव्यः, अवधेयः। नाम अत्र प्रायशः तत्र क्यच्, क्यष्, क्विप् एतादृशाः प्रत्ययाः अत्र अस्माभिः पठिष्यन्ते। तेषु आत्मनेपदार्थं निमित्ताभावात् तेभ्यः नाम क्यजन्तादिभ्यः परस्मैपदसंज्ञकाः प्रत्ययाः एव तत्र भविष्यन्ति। केचन मध्ये मध्ये यथा क्यङ् इति अपि आगमिष्यति, सः ङित्, तत्र चेत् अनुदात्तङ्गितात्मनेपदम् इत्यादयः नियमाः उपस्थास्यन्ते। अतः तत्र वयम् अवधानं करिष्यामः। समीचीनम्। ततः पूर्वं किमुक्तम् आसीत्, व्याख्यातरा किमुच्यमानमस्ति, पदविधित्वेन समर्थपरिभाषायाः प्रवृत्तेः। समर्थः पदविधिः, एवं खलु पदसम्बन्धी विधिः समर्थाश्रितो बोध्यः इति खलु उच्यते। कथयति समर्थपरिभाषायाः प्रवृत्तेः महान्तं पुत्रमिच्छति इत्यत्र पुत्रशब्दात् न क्यच्, इतः सामर्थ्यं नास्ति इति। महान्तं पुत्रमिच्छति।
एवं खलु यतोहि तत्र किमुच्यते समर्थः पदविधिः इति खलु उच्यते। अत्र अभिप्रायः नाम अत्र पुत्रशब्दः यः वर्तते, पुत्रम् इच्छति इत्यत्र तु पुत्रम् इत्येतस्य इच्छति इति क्रियायां साक्षात् अन्वयः अस्ति एव। अन्वयत्वात् सामर्थ्यमपि अस्ति। महान्तं पुत्रम् इच्छति, महान्तमिति यदि तत्र विशेषणं कुर्मः तर्हि महच्छब्दस्य इच्छति क्रियया साक्षात् अन्वयाभावात् सामर्थ्यं नास्ति, सामर्थ्याभावात्। अन्वयः अस्ति परन्तु परम्परया अस्ति। यदि मुख्यस्तु पुत्रः वर्तते, विशेष्यस्य प्राधान्यं भवति, विशेषणस्य न। एवं खलु। अतः प्रकृतसामर्थ्याभावात्, यतोहि पदसम्बन्धी विधिरेव अस्ति नामधातुप्रकरणमपि, वा न वा? पदविधिषु पदविधिरेव एषः विधिः अपि। पदानि आदाय एव अत्रापि विधयः क्रियन्ते अस्माभिः, वा न वा? अतः प्रकृते महान्तं पुत्रमिच्छति इत्यत्र न भवति प्रत्ययः, क्यच्चन भवति इति भावः। अस्तु इति एतादृशानि एव रूपाणि अग्रे अस्माभिः निर्मातव्यानि भविष्यन्ति। तत्र तत्र केचन विशेषाः आयास्यन्ति, ते विशेषास्तु पठिष्यन्ते एव। समीचीनम्। अग्रे इदानीं किम् उच्यते तत् पश्यामः। गव्यतीति मूले अस्ति खलु। वान्तो यि प्रत्यये गव्यति इति कथयति गामात्मनः इच्छति इत्यर्थः। कथं तर्हि? गो अम् क्यच्, गो अम् य सनाद्यन्ताधातवः सोधातुप्रातिपदिकः इत्यनेन अमः लुक् गो य। खलु वान्तो यि प्रत्यये इति पूर्वं पठितं सूत्रमस्माभिः सन्धिप्रकरणे सुष्ठु वयं जानीमः। अतः अवादेशे सति गव्य इति रूपं सिद्धं भवति। अतः गव्यति गव्यतः, गव्यन्ति गव्यसि गव्यत्थः, गव्यतः गव्यामि गव्यावः गव्यामः इति लटि भवति। अस्य अन्यानि अपि रूपाणि अग्रे पठनीयानि सन्ति, परन्तु ततः पूर्वं कश्चन विशेषः इतोपि वक्ष्यते। सद्यः अग्रे औकारान्तात् अपि क्यचः उदाहरणम् उच्यमानमस्ति। तस्यापि लटि रूपं दृष्ट्वा अग्रे के विचाराः सन्ति, ततः युगपद एव अग्रे लिटि अपि रूपाणि, लिडादिष्वपि रूपाणि वक्ष्यामः। कथयति नाव्यतीति, कथयति नावम् आत्मनः इच्छति, नौ अम् क्यच्, नौ य अमः सोधातुप्रातिपदिकः इत्यनेन लोपः। अत्रापि वान्तो यि प्रत्यय इत्यनेन वान्तादेशः अर्थात् आव इति आदेशः। नाव्य नाव्य इति इत्येतस्य क्यजन्तस्य तत्र नामधातुः सिद्धो भवति स्नाद्यन्ताधातवः। अतः नाव्यति नाव्यतः नाव्यन्ति, नाव्यसि नाव्यत्थः नाव्यथः नाव्यामि नाव्यावः नाव्यामः इति इमानि रूपाणि अत्र भवन्ति। सम्यक्। ततः अग्रे कः विशेषः अत्र उच्यमानः वर्तते, तं विशेषम् अधुना अत्र पठेम वयम्। व्याख्याता कथयति, किं कथयति? अपदान्तत्वादिति। मूले पश्यन्तु, गव् य नाव य इत्यत्र उच्यमानं वर्तते। लोपश्चाकल्यसे इति तु न पदान्तयोः यवयोः लोपः स्यात् अशिपरतः इति खलु उच्यते। तर्हि कथयति अपदान्तत्वात्, मूले उक्तं खलु लोपशाकल्यसे इति न अपदान्तत्वात्। कथयति लोपशाकल्यसे इति पदान्ते एव प्रवृत्तेरिति भावः। कथयति अधुना नन्नु अन्तर्वर्तिविभक्त्या पदत्वमस्ति एव इत्यत आह तथा हीति। मूले पश्यन्तु, तथा हि नाम इदानीम् अत्र अन्तर्वर्तिनिविभक्तिः अस्ति खलु, का अम् या लुकालुप्ता वर्तते सुबोधातुप्रातिपदिकयोः इत्यनेन। एवं खलु, तदाश्रित्य पदान्तत्वं लभ्यते एव खलु वकारस्य। अतः पदान्ते विद्यमानस्य अस्य वकारस्य लुक् खलु स्यात्, क्षन्तव्यः।
सत्यं लोपशाकल्यस्य इत्यनेन लोपः खलु स्यात्, एवं किल इति आशङ्क्य अग्रे कथयति। तथा हि इति मूलप्रश्नः, तथा हि अत्र पूर्वपक्षः अवगन्तव्यः। स च मूलेनोक्तः अस्ति, व्याख्यात्र उच्यमानः अस्ति, नाम अन्तर्वर्तिविभक्त्या पदत्वमस्त्येवेति इति खलु उक्तम्। अतः कथयति तथा हि इति, नाम यथा पदत्वं न भवति तथा उच्यते इत्यर्थः। नाम अत्र अन्तर्वर्तिविभक्तिम् आश्रित्यापि पदत्वं न भवति, कथं न भवति, यथा न भवति तदर्थम् अग्रे उपाय उच्यते इति भावः। कथयति तर्हि सूत्रमग्रे उच्यते, नः के इत्यस्ति। प्राथमिकं सूत्रं भवति, नाम प्रथमाध्यायस्थं भवति। तत्र नः इति प्रथमान्तं पदं भवति, के इति सप्तम्यन्तं भवति। नः इत्यत्र अकारः यः अस्ति सः उच्चारणार्थकः भवति, अतः एव कथयति नकारादकार उच्चारणार्थः इति कथयति। सुप्तिङन्तं पदम् इत्यतः सुबन्तं पदम् इत्यनुवर्तते। सुबन्तं नकारेण विशेष्यते, तदन्तविधिः। नकारान्तं सुबन्तं पदशून्यं स्यादिति लभ्यते, एवं खलु कथयति। सुबन्तत्वादेव पदत्वे सिद्धे नियमार्थमिदं क्यग्रहणे क्यच् क्योर्ग्रहणं न तु क्यशः। लोहिता क्यच् ग्रहणे क्योर्ग्रहणम् इति भिन्नः विषयः। पुनः किं पूर्वं किमुक्तं, सुबन्तादेव पदत्वे सिद्धे नियमार्थमिदं, नाम नियमार्थमिदं सूत्रं भवति। तत् कः नियमः, तत् सूत्रार्थं पठित्वा ज्ञास्यते। कथयति अग्रे, क्यग्रहणेन क्यच् क्योर्ग्रहणं, नाम क्यचः क्यङः एव ग्रहणमत्र भवति, न तु क्यशः। क्यश अपि पठिष्यते, लोहितडाद्भ्यः क्यश् वचनम् इति, तस्य अत्र ग्रहणं न भवति। कुतः इति वक्ष्यमाणतया हलन्तात् क्यशो भावात्, नाम सः यः क्यश् विहितः वर्तते सः तु हलन्तेभ्यः नास्ति एव खलु। हलन्तेभ्यः यदि नास्ति तर्हि प्रकृतचर्चायां तु तस्य अन्तर्भावः कर्तुमेव न शक्यते खलु। यतः अत्र तु नान्तमेव पदमिति उच्यमानं वर्तते, न अन्यान्तं पदम् इति भावः। तद् सूत्रार्थं पठित्वा भवन्तः पूर्णतया स्पष्टतां प्राप्स्यन्ति। कथयति, तदाह क्यचि क्यङि चेत्यादिना सूत्रार्थः अवलोक्यते। क्यचि क्यङि च नान्तमेव पदं स्यात्, न अन्यत्। तस्य अचिरेण राजीयति इत्यादिषु प्रयोजनं ज्ञास्यते। नाम क्यच् अथवा क्यङ् परतः भवेत् तर्हि नकारान्तं यद् भवति तस्य एव पदत्वं भवति। एवञ्च अन्तर्वर्तिनीं विभक्तिं समाश्रित्य गौ य नाव य इत्यत्र वकारान्तस्य भागस्य पदान्तत्वं यद् प्राप्यमाणमासीत् तस्य पदान्तत्वं नह्के इत्यनेन नह्के इत्यनेन अपास्तं भवति। सिद्धे तर्हि आरभ्यमाणविधिः नियमाय भवति। सिद्धं पदत्वं तथापि नह्के इत्युच्यते चेत् नियमाय भवति। कः सः नियमः, नाम क्यच् अथवा क्यङ् परतः वर्तते यदि, तर्हि नकारान्तं यद् भवति तस्य एव पदत्वं भवति, नान्यत्। अन्यस्य तु कस्यचित् पदत्वं न भवति इति उच्यते। एवं खलु। अतः प्रकृते गव्यनाव्यतित्यादिषु यः वकारः वर्तते तस्य वकारस्य अपदान्तत्वात् लोपो न भवति इति यदुक्तं तद् अधुना पूर्णतया युज्यते इति भावः। समीचीनं। कथयति अग्रे, ननु गव्याञ्चकार इत्यत्र आमः आर्धधातुकत्वात् तस्मिन् परे वकारात् हलः उत्तरस्य यकारस्य यस्य हलः इति लोपः स्यात्। यस्य हलः इति सूत्रं पूर्वं पठितं खलु। अतः प्रकृते यकारस्य लोपः स्यात्। तथा चेत् गव्याञ्चकार इत्यादिषु प्रयोगेषु यकारस्य श्रवणं न स्यात्। गवाञ्चकार इति किमपि अथवा तद् अनिष्टता स्यात् इति भावः। इत्यतः किमाह सन्निपातेति। मूले किम् उक्तं, सन्निपातपरिभाषया ख्यचो यस्य लोपो न
क्यचः यः यकारः वर्तते तस्य लोपः सन्निपातपरिभाषाकारणान् न भवति। कुतः? नाम लोपः केन तत्र स्यात्? यस्य हलः, नाम हलः परतः यः यकारः तस्य लोपः भवति इति खलु उच्यते। तत्र कथयति अग्रे यकारनिमित्तक अवादेशसम्पन्नवकारस्य यकारलोपं प्रति निमित्तत्वासम्भवादिति भावः। सरलीकृत्य वदामि, गो य नौ य इत्यवस्थायां वान्तोयि प्रत्यय इत्यनेन वान्तादेशः कदा क्रियते? निमित्तं किं? यकारादिः प्रत्ययः परतः अपेक्षितः इति निमित्तं भवति, एवं खलु? इदानीं यकारादिः प्रत्ययः यदि परतो विद्यते तदैव खलु अयं वकारः आगच्छेत्, उत्पद्येत, एवं खलु? अतः गो य नौ य इति अत्र सन्निपातं, नाम द्वयोः सन्निपातं, नाम गो य इति सन्निपातं, नौ य इति सन्निपातं च आश्रित्य उत्पन्नः यः वकारः अवादेशत्वात्, अवादेशानन्तरं सः वकारः तस्य एव यकारस्य यस्य हलः इत्यनेन घातकः अथवा विनाशकः तद्विघातकः न भवितुमर्हति। सन्निपातलक्षणो विधिर्निमित्तं तद्विघातस्य इत्युक्तत्वात्। अतः यकारः भवत्येव इति भावः। गव्याञ्चकार इत्यादीन्येव भवन्ति रूपाणि इति भावः। समीचीनम्। अतः प्रकृते इदानीं रूपाणि वयं वदामः। ततः अग्रे अन्येपि विचाराः अत्र करिष्यन्ते, ते विचाराः गच्छता कालेन अनुपदमेव करिष्यन्ते। अस्तु, गव्यति इत्यत्र गव्य इत्येतस्य नामधातोः लटि अस्माभिः रूपाणि उक्तानि सन्ति। इदानीं लिटि रूपाणि तत्र वदामः। लिटि अपि तत्रापि क्री लिटि आदौ। गव्याञ्चकार गव्याञ्चक्रतुः गव्याञ्चक्रुः गव्याञ्चकर्थ गव्याञ्चक्रतुः गव्याञ्चक्र गव्याञ्चकार गव्याञ्चकर गव्याञ्चकृव गव्याञ्चकृम। सम्यक्। ततः भुविलिटि गव्यां बभूव गव्यां बभूवतुः गव्यां बभूवुः गव्यां बभूविथ गव्यां बभूवथुः गव्यां बभूव गव्यां बभूव गव्यां बभूविव गव्यां बभूविम। असिलिटि गव्यामासा गव्यामासतुः गव्यामासुः गव्यामासितः गव्यामासत्थुः गव्यामासा गव्यामासा गव्यामासिव गव्यामासिम। लुटि गौयीता गौय इति भवति खलु। अतः गौयीता इडागमः भवति, गव्य इता, एवं खलु। तासि यथा भूधातोः भविता इति तद्वदत्रापि लुटिति तासि डादेशादिकं कृत्वा अतो लोपः इत्यनेन अकारलोपः द्रष्टव्यः, तद् न विस्मर्तव्यम्। सम्यक्। पूर्वं पुत्रीय इत्येतस्य लुटि तत्रापि भवति अतो लोपः इत्यनेन, अतः एव पुत्रीयिता इत्यादीनि रूपाणि साधितानि खलु। अस्तु, तर्हि गव्यिता गव्यितारौ गव्यितारः गव्यितासि गव्यितास्थः गव्यितास्थः गव्यितास्मि गव्यितास्वः गव्यितास्मः। लृटि गव्यिष्यति गव्यिष्यतः गव्यिष्यन्ति गव्यिष्यसि गव्यिष्यत्थः गव्यिष्यथः गव्यिष्यामि गव्यिष्यावः गव्यिष्यामः। ततः लोटि गव्यतु गव्यतात् गव्यतां गव्यन्तु गव्यगव्यतात् गव्यतं गव्यत गव्यानि गव्याव गव्याम। लङि अगव्यत् अगव्यताम् अगव्यन् अगव्यः अगव्यतम् अगव्यत अगव्यम् अगव्याव अगव्याम। विधिलिङि गव्येत् गव्येतां गव्येयुः गव्येः गव्येत्तं गव्येत गव्येयं गव्येव गव्येम। आशीर्लिङि गव्यात् गव्यास्तां गव्यासुः गव्याः गव्यास्तं गव्यास्त गव्यासं गव्यास्व गव्यास्म। लुङि अगव्यीत् अगव्यीष्टाम् अगव्यीषुः अगव्यीः अगव्यीष्टम् अगव्यीष्ट अगव्यीषम् अगव्यीष्व अगव्यीष्म। एवं खलु। लृङि अगव्यिष्यत् अगव्यिष्यताम् अगव्यिष्यन् अगव्यिष्यः अगव्यिष्यतम् अगव्यिष्यत अगव्यिष्यम् अगव्यिष्याव अगव्यिष्याम। समीचीनम्।
एवमेव नौ नाम नाव्यति इत्यस्य लटि रूपाणि उक्तानि आसन्। लिटि अधुना वदामः। नाव्याञ्चकार मूले दत्तमपि अस्ति एकं रूपं। नाव्याञ्चकार नाव्याञ्चक्रतुः नाव्याञ्चक्रुः नाव्याञ्चकर्थ नाव्याञ्चक्रतुः नाव्याञ्चक्र नाव्याञ्चकार नाव्याञ्चक्र नाव्याञ्चकृव नाव्याञ्चकृम भुविलिटि। नाव्यां बभूव नाव्यां बभूवतुः नाव्यां बभूवुः नाव्यां बभूविथ नाव्यां बभूवथुः नाव्यां बभूव नाव्यां बभूव नाव्यां बभूविव नाव्यां बभूविम असिलिटि। नाव्यामास नाव्यामासतुः नाव्यामासुः नाव्यामासिथ नाव्यामासथुः नाव्यामास नाव्यामास नाव्यामासिव नाव्यामासिम। समीचीनं। ततः लुट् भवति अग्रे। नाव्विता एकं रूपं मूले दत्तमस्ति, अन्यानि वयं वदामः। नाव्विता नाव्वितारौ नाव्वितारः नाव्वितासि नाव्वितास्थः नाव्वितास्थ नाव्वितास्मि नाव्वितास्वः नाव्वितास्मः। लृटि। नाव्यिष्यति नाव्यिष्यतः नाव्यिष्यन्ति नाव्यिष्यसि नाव्यिष्यत्थः नाव्यिष्यथः नाव्यिष्यामि नाव्यिष्यावः नाव्यिष्यामः। लोटि। नाव्यतु नाव्यतात् नाव्यतां नाव्यन्तु नाव्यनाव्यतात् नाव्यतं नाव्यत नाव्यानि नाव्याव नाव्याम। लङि। अनाव्यत् अनाव्यताम् अनाव्यन् अनाव्यः अनाव्यतम् अनाव्यत अनाव्यम् अनाव्याव अनाव्याम। विधिलिङि। नाव्येत् नाव्येतां नाव्येयुः नाव्येः नाव्येतं नाव्येत नाव्येयं नाव्येव नाव्येम। आश्रिलिङि। नाव्यात् नाव्यास्तां नाव्यासुः नाव्याः नाव्यास्तं नाव्यास्त नाव्यासं नाव्यास्व नाव्यास्म। लुङि। अनाव्यीत् अनाव्यिष्टाम् अनाव्यिषुः अनाव्यीः अनाव्यिष्टम् अनाव्यिष्ट अनाव्यिषम् अनाव्यिष्व अनाव्यीष्म। लृङि। अनाव्यिष्यत् अनाव्यिष्यताम् अनाव्यिष्यन् अनाव्यिष्यः अनाव्यिष्यतम् अनाव्यिष्यत अनाव्यिष्यम् अनाव्यिष्याव अनाव्यिष्याम इति इमानि रूपाणि भवन्ति। अग्रे कश्चन विशेषः पठ्यमानः वर्तते। गव्यीते व्याख्यात्र गव्यीता इत्यत्र उक्तं किम् इति अतो लोपः इति अस्तु, तदस्माभिः उक्तमेव। अग्रे राजीयति इति कथयति। तत्र कथयति नलोप इति विग्रहं दर्शयति। राजानम् इच्छति इत्यर्थः, नाम राजानम् आत्मनः इच्छति इत्यर्थः। कथयति इत्यर्थे क्यचि राजन् अं क्यच् राजन् अं य सुपोधातु प्रातिपदिकयोः राजन् य तदेव कथयति। राजन् यति नाम धातुत्वात् लट् लटः तिवादेशः। राजन् यति इति स्थिते नह्के इति पदत्वात् नकारस्य लोपः इत्यर्थः। नह्के इति नियमविशेषात् नकारस्य लोपः भवति। कुतः? पदत्वात्। समीचीनम्। गव्यति नाव्यति इत्यादिषु तु न भवति, नान्तमेव पदत्वं भजति इति नियमात् सिद्धे सति आरभ्यमाणो विधिनियमाय भवति इति हेतोः। समीचीनं। कथयति कृते न लोपे का स्थितिः जाता? राज य कथयति क्यचि च इति अकारस्य ईत्वमिति मत्वा आह राजीयति इति भवति। कथयति न च ईत्वे कर्तव्ये न लोपस्य असिद्धत्वं शङ्क्यं न लोपः स्वसुरसंज्ञातु विधिषु इति नियमादित्यलं स च नियमः अस्माभिः पूर्वं पठितः अस्ति शब्दाधिकारे। राजन् शब्दपठनसन्दर्भे एव पठितः सः। तत्रापि तत्र राजभ्यां राजभिः इत्यादि रूपसाधनवेलायां सुष्ठु अयं नियमः पठितः। न लोपः स्वसुरसंज्ञातु विधिषु राजाश्वः इत्यपि तत्र प्रयोजनं दृष्टम्। अस्तु, तत्सर्वं वयं जानीमः, पठितमस्ति। रूपाणि वदामः। आम्, तत्र राजीयति राजीयतः राजीयन्ति एवं खलु। राजीयसि राजीयत्थः राजीयथ राजीयामि राजीयावः राजीयामः। लिडि। राजीयाञ्चकार राजीयाञ्चक्रतुः राजीयाञ्चक्रुः राजीयाञ्चकर्थ राजीयाञ्चक्रतुः राजीयाञ्चक्र राजीयाञ्चकार राजीयाञ्चकृव राजीयाञ्चकृम राजीयाञ्चकार राजीयाञ्चक्र राजीयाञ्चकृव राजीयाञ्चकृम इति उत्तमपुरुषः। भुविलिटि। राजीयां बभूव राजीयां बभूवतुः राजीयां बभूवुः राजीयां बभूविथ राजीयां बभूवथुः राजीयां बभूव राजीयां बभूव राजीयां बभूविव राजीयां बभूविम। असिलिटि।
राजीयामास राजीयामास तुः राजीयामासुः राजीयामासिथ राजीयामास थुः राजीयामास राजीयामास राजीयामासिव राजीयामासिम लुटि राजीयिता राजीयितारो राजीयितारः राजीयितासि राजीयितास्थः राजीयितास्थः राजीयितास्मि राजीयितास्वः राजीयितास्मः लुटि राजीष्यति राजीष्यतः राजीष्यन्ति राजीष्यसि राजीष्यत्थः राजीष्यथः राजीष्यामि राजीष्यावः राजीष्यामः लोटि राजीयतु राजीयतात् राजीयतां राजीयन्तु राजीय राजीयतात् राजीयतं राजीयत राजीयानि राजीयाव राजीयाम लङि अराजीयत् अराजीयताम् अराजीयन् अराजीयः अराजीयतम् अराजीयत अराजीयम् अराजीयाव अराजीयाम विधिलिङि राजीयेत् राजीयेतां राजीयेरन् राजीयेत् राजीयतां राजीयेतां राजीयेयुः राजीयेः राजीयेतं राजीयेत राजीयेयं राजीयेव राजीयेम आशिलिङि राजीयात् यकारद्वयस्य श्रवणं भविष्यति राजीयात् राजीयास्तां राजीयासुः राजीयाः राजीयास्तां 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 राजीयासुः राजीयाः राजीयास्तं राजीयास्त राजीयासं राजीयास्व राजीयास्म लुङि अराजीयीत् अराजीयिष्टाम् अराजीयिषुः अराजीयीः मध्यमपुरुषे अराजीयीः अराजीयिष्टम् अराजीयिष्ट अराजीयिषम् अराजीयिष्व अराजीयिष्म लृङि अराजीयिष्यत् अराजीयिष्यताम् अराजीयिष्यन् अराजीयिष्यः अराजीयिष्यतम् अराजीयिष्यत अराजीयिष्यम् अराजीयिष्याव अराजीयिष्याम इति इमानि रूपाणि भवन्ति समीचीनम् इदानीम् अग्रे केचन विशेषाः अत्र पुनः उच्यमानाः सन्ति कथयति ननु त्वाम् आत्मनः इच्छति माम् आत्मनः इच्छति इत्यत्र युष्मदस्मद्भ्यां क्यचि एवं खलु युष्मद् अं क्यच् अस्मद् अं क्यच् इति भवति खलु स्थितिः धात् पवयवत्वात् सुपो लुकि एवं खलु युष्मद् य अस्मद् अ प्रत्ययलक्षणाभावात् खलु प्रत्ययलक्षणत्वं न भवति खलु त्वमावेकवचने इति कथं त्वमौ स्याताम् एवं किल अपि च त्वमावेकवचने इति सूत्रं सुष्ठु अस्माभिः शब्दाधिकारप्रकरणे पठितं वर्तते स्मर्तव्यम् अर्थः स्मर्तव्यः उदाहरणादिषु अधुनैव बुद्धिः कर्तव्या यदि अत्रत्यः विचारः सम्यक् अवगन्तव्यः तत्र उक्तम् एकस्य उक्तौ युष्मदस्मदोः मपर्यन्तस्य त्वमौ स्तः विभक्तौ इत्युच्यते किमुच्यते विभक्तौ तर्हि अत्र किमुच्यमानमस्ति पश्यन्तु प्रत्ययलक्षणाभावात् कुतः लुकालुप्तत्वम् अस्ति खलु अतः प्रत्ययलक्षणत्वं न भवति त्वमावेकवचने इति कथं त्वमौ स्यातां त्वमौ कथं वा स्याताम् इत्युच्यते विभक्तौ परत एव तद्विधानात् विभक्तौ परत एव तौ विधीयेते खलु इत्यत आह किं प्रत्ययोत्तरपदयोश्च साक्षात् ततः अग्रिममेव सूत्रं भवति कौमुद्यां न अष्टाध्याय्यां कौमुद्यां तु त्वमावेकवचने इति शब्दाधिकारे प्रत्ययोत्तरपदयोश्च इति तद्धिते वर्तते सम्यक् कथयति प्रत्ययोत्तरपदयोश्च मूले उक्तं खलु प्रत्ययोत्तरपदयोश्च कोऽर्थः पठितः आसीत् स्मरन्ति वा मपर्यन्तयोः एतयोः एकार्थवाचिनोः त्वमौ स्तः प्रत्यये उत्तरपदे च परतः अत्र प्रत्ययपरकत्वमस्ति खलु कः सः क्यच् कथयति सुपो लुकालुप्तत्वेऽपि क्यचमादाय मपर्यन्तस्य त्वाम् इति भावः त्वमौ इति भावः न युष्मद् य अस्मद् य इति मपर्यन्तस्य त्व क्रमशः त्व म इति भवति इति भावः अद् तु तथैव तिष्ठति खलु पररूपेण त्वद् य मद् य इति लभ्यते एवं खलु अतः त्वज्जिति मज्जिति इति रूपाणि भवन्ति तर्हि त्वाम् आत्मनः इच्छति त्वज्यति माम् आत्मनः इच्छति मज्जति
इत्येवं रूपाणि अत्र भवन्ति। तर्हि अग्रे इतोपि विशेषः अस्ति। युष्मद्यति अस्मद्यति इत्यपि अस्ति, तानि अपि रूपाणि भवन्ति, परन्तु आदौ त्वद्यति मद्यति इत्यनयोः रूपाणि कथयामः आदौ सर्वाणि अपि। तत्र लटि त्वद्यति त्वद्यतः त्वद्यन्ति त्वद्यसि त्वद्यथः त्वद्यथः त्वद्यामि त्वद्यावः त्वद्यामः त्वद्या इति नामधातुः खलु भवति अत्र, अतः क्लेशः एव नास्ति रूपाणां कथने। लिटि त्वद्याञ्चकार त्वद्याञ्चक्रतुः त्वद्याञ्चक्रुः, त्वद्याञ्चकर्थ त्वद्याञ्चक्रथुः त्वद्याञ्चक्र, त्वद्याञ्चकार त्वद्याञ्चक्र त्वद्याञ्चकृव त्वद्याञ्चकृम। भुविलिटि त्वद्यां बभूव त्वद्यां बभूवतुः त्वद्यां बभूवुः त्वद्यां बभूविथ त्वद्यां बभूवथुः त्वद्यां बभूव त्वद्यां बभूव त्वद्यां बभूविव त्वद्यां बभूविम। सम्यक्। असिलिटि त्वद्यामास त्वद्यामासतुः त्वद्यामासुः त्वद्यामासिथ त्वद्यामासतुः त्वद्यामास त्वद्यामास त्वद्यामासिव त्वद्यामासिम। सम्यक्, समीचीनम्। अत्र एकः विषयः अग्रे पठिष्यते, एकं सूत्रं, ह्यस्य विभाषा, अग्रिममेव सूत्रमस्ति, न के इत्यनन्तरमेव अत्रैव अग्रे सूत्रं पठिष्यते। हलः परयोः क्यच्क्योः लोपः वा स्यादार्धधातुके इति, तस्य अत्र लिटि प्रवृत्तिः वर्तते। अतः क्यचः क्यङः वा लोपपक्षे प्रकृते त्वदाञ्चकार इत्यादीनि अपि रूपाणि भविष्यन्ति। यद्यपि सः विषयः पठिष्यते खलु, तथापि तत्र हलः परयोः एषा विशिष्टा व्यवस्था अस्माभिः स्मर्तव्या। सम्यक्। तर्हि पक्षे अत्र त्वदाञ्चकार त्वदाञ्चक्रतुः त्वदाञ्चक्रुः त्वदाञ्चकर्थ त्वदाञ्चक्रतुः त्वदाञ्चक्र त्वदाञ्चकार त्वदाञ्चक्र त्वदाञ्चकृव त्वदाञ्चकृम। भुविलिटि त्वदां बभूव त्वदां बभूवतुः त्वदां बभूवुः त्वदां बभूविथ त्वदां बभूवथुः त्वदां बभूव त्वदां बभूव त्वदां बभूविव त्वदां बभूविम। असिलिटि त्वदामास त्वदामासतुः त्वदामासुः त्वदामासिथ त्वदामासथुः त्वदामास त्वदामास त्वदामासिव त्वदामासिम। समीचीनम्। इदानीं क्यस्य च इत्यस्य नाम इदानीं लुटि वदामः। क्यस्य च इत्यस्य इत्यनेन यकाराकारलोपाभावपक्षे लुटि त्वद्दिता त्वद्दितारु त्वद्दितारः त्वद्दितासि त्वद्दितास्थः त्वद्दितास्थः त्वद्दितास्मि त्वद्दितास्वः त्वद्दितास्मः। यकारलोपपक्षे त्वदिता त्वदितारौ त्वदितारः त्वदितासि त्वदितास्थः त्वदितास्थ त्वदितास्मि त्वदितास्वः त्वदितास्मः। एवं खलु। त्वद्यति इति लटि तु इदं न प्रवर्तते खलु, यतोहि मध्ये शप् आगच्छति, अतः हलः परत्वं नैव। त्वद्य इति तु तथैव खलु तत्रापि। सत्यं, तथा न वक्तव्यम्। आर्धधातुके परे क्यस्य च इत्येतस्य कृते आर्धधातुके परे इत्युच्यते। आर्धधातुलकारसन्दर्भः एव अयं विकल्पेन यलोपः। सम्यक्। तर्हि लुटि यलोपपक्षे त्वदिता त्वदितारौ त्वदितारः त्वदितासि त्वदितास्थः त्वदितास्थः त्वदितास्मि त्वदितास्वः त्वदितास्मः। लृटि यलोपाभावपक्षे त्वद्दिश्यति त्वद्दिश्यतः त्वद्दिश्यन्ति त्वद्दिश्यसि त्वद्दिश्यथः त्वद्दिश्यथः त्वद्दिश्यामि त्वद्दिश्यावः त्वद्दिश्यामः। यलोपपक्षे क्यस्य च इत्यस्य क्यस्य विभाषा इत्यनेन यलोपपक्षे त्वदिश्यति त्वदिश्यतः त्वदिश्यन्ति त्वदिश्यसि त्वदिश्यथः त्वदिश्यथः त्वदिश्यामि त्वदिश्यावः त्वदिश्यामः। लोटि अयम् अत्र आर्धधातुक त्वम् आर्धधातुकपरकत्वं न लभ्यते, अतः अत्र क्यस्य विभाषा इति पठिष्यमाणविधिः न प्रवर्तते। अतः त्वद्यति त्वद्यतः त्वद्यन्तु त्वद्यत् त्वद्यत् त्वद्यतु त्वद्यतात् त्वद्यतां त्वद्यन्तु त्वद्य त्वद्यतात् त्वद्यतं त्वद्यत त्वद्यानि त्वद्याव त्वद्याम लङि। अत्वद्यत् अत्वद्यताम् अत्वद्यन् अत्वद्यः अत्वद्यतम् अत्वद्यत अत्वद्यम् अत्वद्यम् अत्वद्याव अत्वद्याम विधिः। त्वद्येत् त्वद्येतां त्वद्येयुः त्वद्येः त्वद्येतं त्वद्येत त्वद्येयं त्वद्येव त्वद्येम। आशीर्लिङि अनैव एवम् आशीर्लिङि त्वद्यात् त्वद्यास्तां त्वद्यासुः त्वद्याः त्वद्यास्तं त्वद्यास्त त्वद्यासं त्वद्यास्व त्वद्यास्म। लुङि अत्वद्यीत् अत्वद्दिष्टाम् अत्वद्दिषुः अत्वद्यीः अत्वद्दिष्टाम् अत्वद्दिष्ट अत्वद्दिष्टम् अत्वद्दिष्ट अत्वद्दिश् अत्वद्दिषम् अत्वद्दिष्व अत्वद्दिष्म। यलोपा
यलोपपक्षे अत्वदीत् अत्वदिष्टाम् अत्वदिशुः अत्वदीः अत्वदिष्टम् अत्वदिष्ट अत्वदिशम् अत्वदिष्व अत्वदिशम् अत्वदिष्म लृङि यलोपाभावपक्षे अत्वद्जिष्यत् अत्वद्जिष्यताम् अत्वद्जिष्यन् अत्वद्जिष्यः अत्वद्जिष्यतम् अत्वद्जिष्यत अत्वद्जिष्यम् अत्वद्जिष्याव अत्वद्जिष्याम यलोपपक्षे अत्वदिष्यत् अत्वदिष्यताम् अत्वदिष्यन् अत्वदिष्यः अत्वदिष्यतम् अत्वदिष्यत अत्वदिष्यम् अत्वदिष्याव अत्वदिष्याम सम्यक् इति त्वद्यति त्वद्य इति क्यजन्तस्य रूपाणि उक्तानि मद्य इति क्यजन्तस्य रूपाणि अग्रिमे पाठे वयं पठिष्यामः अद्यतनपाठः तावत् अत्रैव अस्माभिः उपसंह्रियते मङ्गलं कुर्मः श्रौत्रार्हन्ति च नैर्गुण्यैर्महर्षिभिरहरिदिवन्तोऽष्टु यमानोऽप्यगुणो विभुर्विजयते तरां पूर्वार्धे कृता सूर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः एवञ्च तिङन्ते नामधातुप्रकरणस्यास्य अस्माकं क्रमे एषः प्रथमः पाठः सम्पन्नतां गतः नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः